श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहर्दिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 27 पाठः गतपाठः प्रवृत्तः। अस्मिन् 27 पाठे तत्र वयं सर्वादौ तावत् विगतपाठे आरब्धं त्रसधारणे इति धातुं पठितवन्तः, अस्य रूपाणि च पठितवन्तः। तदनन्तरम् उध्रस उञ्छे मुच प्रमोचने मोदने च वस स्नेहच्छेदापहरणेषु चरसंशये च्युसहने च्युस इत्येके इति एतानि रूपाणि वयं दृष्टवन्तः। नाम एतेषां धातूनां रूपाणि दृष्टवन्तः। ततः अग्रे भुवो अवकल्कने इति धातुः अस्माभिः पठ्यमानः वर्तते। नाम भू इत्येव धातुः, परन्तु अस्य अर्थभेदः भवति इति। तत्र अवकल्कनं मिश्रीकरणम् इत्येकेति मूले उक्तं। चिन्तनमित्यन्ये, चिन्तनार्थे अपि अयं प्रयुज्यते इति अनैः कैश्चिद् उच्यते इत्युक्तं। ततः तत्र अस्य रूपाणि अग्रे वक्तव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यापङ्क्तयः याः प्रवृत्ताः ताः इत्थमासन्। च्यु सहन इति च्यावयति अचुच्यवत्। भुवो अवकल्कने इति अवकल्कनवृत्तेर्भूधातोरणिच् स्यात् इत्यर्थः इति तत्र पठितम्। एवञ्च अयं पाठः 27 पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे चुरादिप्रकरणस्य अस्य 28तमः पाठः अथवा 28 एषः पाठः आरब्धो भवति। तत्र अस्य भू इत्येतस्य धातोः एव अस्माभिः रूपाणि वक्तव्यानि सन्ति। तत्र लटः एकं रूपं मूले प्रदत्तं दृश्यते, भावयति परस्मैपदे। अन्यानि रूपाणि वयं वदामः। भावयति, भावयतः, भावयन्ति, भावयसि, भावयथः, भावयथ, भावयामि, भावयावः, भावयामः। आत्मनेपदपक्षे भावयते, भावयेते, भावयन्ते, भावयसे, भावयेथे, भावयध्वे, भावये, भावयावहे, भावयामहे। एवं खलु। तदनन्तरं भुवि लिटि भावयां बभूव, भावयां बभूवतुः, भावयां बभूवुः, भावयां बभूवथुः, भावयां भावयां बभूविथ, भावयां बभूवथुः, भावयां बभूव, भावयां बभूव, भावयां बभूविव, भावयां बभूविम। असः असिलिटि भावयामास, भावयामासतुः, भावयामासुः, भावयामासिथ, भावयामासथुः, भावयामास, भावयामास, भावयामासिव, भावयामासिम। लुटि परस्मैपदपक्षे भावयिता, भावयितारौ, भावयितारः। नैव आत्मनेपदपक्षे लिटि भावयाञ्चक्रे, भावयाञ्चक्राते, भावयाञ्चक्रिरे, भावयाञ्चकृषे, भावयाञ्चक्राथे, भावयाञ्चकृड्भे,
भावयाञ्चक्रे भावयाञ्चक्रुवहे भावयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे भावयिता भावयितारु भावयितारः भावयितासि भावयितास्थः भावयितास्था भावयितास्मि भावयितास्वः भावयितास्मः। आत्मनेपदपक्षे भावयिता भावयितारौ भावयितारः भावयितासे भावयितासाथे भावयिताध्वे भावयिताहे भावयितास्वहे भावयितास्महे। समीचीनं। ततः लृटि परस्मैपदपक्षे भावयिष्यति भावयिष्यतः भावयिष्यन्ति भावयिष्यसि भावयिष्यथः भावयिष्यथ भावयिष्यामि भावयिष्यावः भावयिष्यामः। आत्मनेपदपक्षे भावयिता भावयितारौ भावयितारः भावयितासे भावयितासाथे भावयिताध्वे भावयिताहे भावयितास्वहे भावयितास्महे। नैव लृटि आत्मनेपदे खलु उक्तानि वक्तव्यानि मया। भावयिष्यते भावयिष्येते भावयिष्यन्ते भावयिष्यसे भावयिष्येथे भावयिष्यध्वे भावयिष्ये भावयिष्यावहे भावयिष्यामहे। लोटि परस्मैपदपक्षे भावयतु भावयतात् भावयतां भावयन्तु भावय भावयतात् भावयतं भावयत भावयानि भावयाव भावयाम। आत्मनेपदपक्षे भावयतां भावयेतां भावयन्तां भावयस्व भावयेतां भावयध्वं भावयै भावयावहै भावयामहै। लङि परस्मैपदपक्षे अभावयत् अभावयताम् अभावयन् अभावयः अभावयतम् अभावयत अभावयम् अभावयाव अभावयाम। आत्मनेपदपक्षे अभावयत अभावयेताम् अभावयन्ताम् अभावयथाः अभावयेथाम् अभावयध्वम् अभावये अभावयावहि अभावयामहि। विधिलिङ्गि परस्मैपदपक्षे भावयेत् भावयेतां भावयेयुः भावयेः भावयेतं भावयेत भावयेयं भावयेव भावयेम। आत्मनेपदपक्षे भावयेत भावयेयातां भावयेरन् भावयेथाः भावयेयाथां भावयेध्वं भावयेय भावयेवहि भावयेमहि। आशीलिङ्गि परस्मैपदपक्षे भाव्यात् भाव्यास्तां भाव्यासुः भाव्याः भाव्यास्तं भाव्यास्ता भाव्यासं भाव्यास्व भाव्यास्म। आत्मनेपदपक्षे भावयीशीष्ट भावयीशीयास्तां भावयीशीरन् भावयीशीष्ठाः भावयीशीयास्थां भावयीशीध्वं भावयीशीय भावयीशीवहि भावयीशीमहि। लुङि परस्मैपदपक्षे अबीभवत् अबीभवताम् अबीभवन् अबीभवः अबीभवतम् अबीभवत अबीभवम् अबीभवाव अबीभवाम। आत्मनेपदपक्षे अबीभवता अबीभवेताम् अबीभवन्त अबीभवथाः अबीभवेथाम् अबीभवध्वम् अबीभवे अबीभवावहि अबीभवामहि। आशीलिङ्गि परस्मैपदपक्षे अभावयिष्यत् अभावयिष्यताम् अभावयिष्यन् अभावयिष्यः अभावयिष्यतम् अभावयिष्यत अभावयिष्यम् अभावयिष्याव अभावयिष्याम। आत्मनेपदपक्षे अभावयिष्यत अभावयिष्येताम् अभावयिष्यन्त अभावयिष्यथाः अभावयिष्येथाम् अभावयिष्यध्वम् अभावयिष्ये अभावयिष्यावहि अभावयिष्यामहि। इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते कृपेश्च। तत्र व्याख्याता कथयति अवकल्कनवृत्तेः कृपेः णिच स्यादित्यर्थः। कृपूसामर्थ्येति यः धातुः पूर्वं पठितः तद्विषये इदमुच्यमानमस्ति। कल्पयति इति मूले एकं रूपं दत्तं खलु कल्पयति। कथयति कृपोरोलः इति लत्वम् इत्युच्यते। अतः अस्य रूपाणि वदामः। अग्रे अत्र गणसूत्रं किञ्चन अस्ति तत् पश्चात् पश्यामः। अग्रे लटि परस्मैपदपक्षे तत्र
तत्र कल्पयति कल्पयतः कल्पयन्ति कल्पयसि कल्पयथः कल्पयथ कल्पयामि कल्पयावः कल्पयामः आत्मनेपदपक्षे कल्पयसे कल्पयेथे कल्पयध्वे कल्पये कल्पयावहे कल्पयामहे ततः नाम लिटिपरस्मैपदपक्षे कल्पयाञ्चकार कल्पयाञ्चक्रतुः कल्पयाञ्चक्रुः कल्पयाञ्चकर्थ कल्पयाञ्चक्रतुः कल्पयाञ्चक्र कल्पयाञ्चकार कल्पयाञ्चकर कल्पयाञ्चकृप कल्पयाञ्चकृम भुवि लिटि कल्पयाम्बभूव कल्पयाम्बभूवतुः कल्पयाम्बभूवुः कल्पयाम्बभूविथ कल्पयाम्बभूवथुः कल्पयाम्बभूव कल्पयाम्बभूव कल्पयाम्बभूविव कल्पयाम्बभूविम ततः असिलिटि कल्पयामास कल्पयामासतुः कल्पयामासुः कल्पयामासिथ कल्पयामासथुः कल्पयामास कल्पयामास कल्पयामासिव कल्पयामासिम आत्मनेपदपक्षे कल्पयाञ्चक्रे कल्पयाञ्चक्राते कल्पयाञ्चक्रिरे कल्पयाञ्चकृषे कल्पयाञ्चक्राथे कल्पयाञ्चकृड्ढे कल्पयाञ्चक्रे कल्पयाञ्चकृवहे कल्पयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे कल्पयिता कल्पयितारौ कल्पयितारः कल्पयितासि कल्पयितास्थः कल्पयितास्था कल्पयितास्मि कल्पयितास्वः कल्पयितास्मः आत्मनेपदपक्षे कल्पयिता कल्पयितारौ कल्पयितारः कल्पयितासे कल्पयितासाथे कल्पयिताध्वे कल्पयिताहे कल्पयितास्वहे कल्पयितास्महे लृटि परस्मैपदपक्षे कल्पयिष्यति कल्पयिष्यतः कल्पयिष्यन्ति कल्पयिष्यसि कल्पयिष्यथः कल्पयिष्यथ कल्पयिष्यामि कल्पयिष्यावः कल्पयिष्यामः आत्मनेपदपक्षे कल्पयिष्यते कल्पयिष्येते कल्पयिष्यन्ते कल्पयिष्यसे कल्पयिष्येथे कल्पयिष्यध्वे कल्पयिष्ये कल्पयिष्यावहे कल्पयिष्यामहे ततः लोटि परस्मैपदपक्षे कल्पयतु कल्पयतात् कल्पयतां कल्पयन्तु कल्पय कल्पयतात् कल्पयतं कल्पयत कल्पयानि कल्पयाव कल्पयाम आत्मनेपदपक्षे कल्पयतां कल्पयेतां कल्पयन्तां नैव कल्पयतां कल्पयेतां कल्पयन्तां कल्पयस्व कल्पयेथां कल्पयध्वं कल्पयै कल्पयावहै कल्पयामहै लङि परस्मैपदपक्षे अकल्पयत् अकल्पयताम् अकल्पयन् अकल्पयः अकल्पयतम् अकल्पयता अकल्पयम् अकल्पयाव अकल्पयाम आत्मनेपदपक्षे अकल्पयता अकल्पयेताम् अकल्पयन्त अकल्पयथाः अकल्पयेथाम् अकल्पयध्वम् अकल्पये अकल्पयावहि अकल्पयामहि विधिलिङि परस्मैपदपक्षे कल्पयेत् कल्पयेतां कल्पयेयुः कल्पयेः कल्पयेतं कल्पयेत कल्पयेयं कल्पयेव कल्पयेम आत्मनेपदपक्षे कल्पयेत कल्पयेयातां कल्पयेरन् कल्पयेथाः कल्पयेयाथां कल्पयेध्वं कल्पयेय कल्पयेवहि कल्पयेमहि आशीर्लिङि परस्मैपदपक्षे कल्प्यात् कल्प्यास्तां कल्प्यासुः कल्प्याः कल्प्यास्तं कल्प्यास्ता कल्प्यासं कल्प्यास्व कल्प्यास्म आत्मनेपदपक्षे कल्पयीषीष्ट कल्पयीषीयास्तां कल्पयीषीरन् कल्पयीषीष्ठाः कल्पयीषीयास्थां कल्पयीषीढ्वं कल्पयीषीय कल्पयीषीवहि कल्पयीषीमहि लुङि परस्मैपदपक्षे अचकल्पत् अचकल्पताम् अचकल्पन् अचकल्पः अचकल्पतम् अचकल्पता अचकल्पम् अचकल्पाव अचकल्पाम आत्मनेपदपक्षे अचकल्पत अचकल्पेताम् अचकल्पन्त अचकल्पथाः अचकल्पेथाम् अचकल्पध्वम् अचकल्पे अचकल्पावहि अचकल्पामहि लृङि परस्मैपदपक्षे अकल्पयिष्यत् अकल्पयिष्यताम् अकल्पयिष्यन् अकल्पयिष्यः अकल्पयिष्यतम् अकल्पयिष्यत अकल्पयिष्यम् अकल्पयिष्याव अकल्पयिष्याम आत्मनेपदपक्षे अकल्पयिष्यत अकल्पयिष्येताम् अकल्पयिष्यन्त अकल्पयिष्यथाः अकल्पयिष्येथाम् अकल्पयिष्यध्वम् अकल्पयिष्ये अकल्पयिष्यावहि अकल्पयिष्यामहि अग्रे किं कथयति इति चेत् आस्वदः सकर्मकात्
इत्युच्यते। नाम गणसूत्रमस्ति। कोऽर्थः इति चेत् व्याख्याता कथयति अत्र आङ् अभिविधौ तदाह स्वदिम् अभिव्याप्येति। मूले स्वदिम् अभिव्याप्य सम्भवत्कर्मभ्यः एवणिच् कथयति। तत्र श्वद आस्वादने इत्यस्य अकर्मकत्वादाह सम्भवत्कर्मभ्यः नाम यस्याम् अवस्थायां सकर्मकत्वं तेषां धातूनां भवति इति भावः, तेभ्यः णिच् प्रत्ययः भवति स्वार्थे इति भावः। कथयति इतः आरभ्य आस्वदीयाः सकर्मकाः स्वदिस्त्वकर्मकः, स्वदि धातुस्तु अकर्मकः भवति इति भावः। सम्भवत्कर्मभ्यः एव णिच् भविष्यति, सम्भवत्कर्माणः येन सन्ति धातवः तेभ्यस्तु णिच् न भविष्यति इति एवकारेणापि उच्यमानमस्ति खलु इति भावः। गच्छामः अग्रे। तादृश नाम णिज्रहितः धातुः अपि कश्चन यदि स्यात् नाम सकर्मकः नास्ति तस्य रूपं कथमग्रे वदेत् इति द्रक्ष्यामः। अस्तु। ग्रसग्रहणे इत्यस्ति। तत्र ग्रासयति फलम् इति कथयति। फलं ग्रासयति इति नाम ग्राहयति इति भावः। ण्यन्तः उपधावृद्धौ च सत्याम् ण्यन्तः अयं धातु ग्रासी इति सिद्ध्यति। अतः तत्र लटि ग्रासयति, ग्रासयतः, ग्रासयन्ति, ग्रासयसि, ग्रासयथः, ग्रासयथ, ग्रासयामि, ग्रासयावः, ग्रासयामः। आत्मनेपदपक्षे ग्रासयते, ग्रासयेते, ग्रासयन्ते, ग्रासयसे, ग्रासयेथे, ग्रासयध्वे, ग्रासये, ग्रासयावहे, ग्रासयामहे। लिटि परस्मैपदपक्षे ग्रासयाञ्चकार, ग्रासयाञ्चक्रतुः, ग्रासयाञ्चक्रुः, ग्रासयाञ्चकर्थ, ग्रासयाञ्चक्रतुः, ग्रासयाञ्चक्र, ग्रासयाञ्चक्र, ग्रासयाञ्चकार, ग्रासयाञ्चक्र, ग्रासयाञ्चकृव, ग्रासयाञ्चकृम। भुवि लिटि ग्रासयां बभूव, ग्रासयां बभूवतुः, ग्रासयां बभूवुः, ग्रासयां बभूविथ, ग्रासयां बभूवथुः, ग्रासयां बभूव, ग्रासयां बभूव, ग्रासयां बभूविव, ग्रासयां बभूविम। असि लिटि ग्रासयामास, ग्रासयामासतुः, ग्रासयामासुः, ग्रासयामासिथ, ग्रासयामासथुः, ग्रासयामास, ग्रासयामास, ग्रासयामासिव, ग्रासयामासिम। आत्मनेपदपक्षे ग्रासयाञ्चक्रे, ग्रासयाञ्चक्राते, ग्रासयाञ्चक्रिरे, ग्रासयाञ्चकृषे, ग्रासयाञ्चक्राथे, ग्रासयाञ्चकृड्वे, ग्रासयाञ्चक्रे, ग्रासयाञ्चकृवहे, ग्रासयाञ्चकृमहे। लुटि परस्मैपदपक्षे ग्रासयिता, ग्रासयितारो, ग्रासयितारः, ग्रासयितासि, ग्रासयितास्थः, ग्रासयितास्थः, ग्रासयितास्मि, ग्रासयितास्वः, ग्रासयितास्मः। आत्मनेपदपक्षे ग्रासयिता, ग्रासयितारो, ग्रासयितारः, ग्रासयितासे, ग्रासयितासाथे, ग्रासयिताद्वे, ग्रासयिताहे, ग्रासयितास्वहे, ग्रासयितास्महे। लृटि परस्मैपदपक्षे ग्रासयिष्यति, ग्रासयिष्यतः, ग्रासयिष्यन्ति, ग्रासयिष्यसि, ग्रासयिष्यथः, ग्रासयिष्यथ, ग्रासयिष्यामि, ग्रासयिष्यावः, ग्रासयिष्यामः। आत्मनेपदपक्षे ग्रासयिष्यते, ग्रासयिष्येते, ग्रासयिष्यन्ते, ग्रासयिष्यसे, ग्रासयिष्येथे, ग्रासयिष्यद्वे, ग्रासयिष्ये, ग्रासयिष्यावहे, ग्रासयिष्यामहे। लोटि परस्मैपदपक्षे ग्रासयतु, ग्रासयतात्, ग्रासयतां, ग्रासयन्तु, ग्रासय, ग्रासयतात्, ग्रासयतं, ग्रासयत, ग्रासयानि, ग्रासयाव, ग्रासयाम। आत्मनेपदपक्षे ग्रासयतां, ग्रासयेतां, ग्रासयन्तां, ग्रासयस्व, ग्रासयेथां, ग्रासयध्वं, ग्रासयै, ग्रासयावहै, ग्रासयामहै। लङि परस्मैपदपक्षे अग्रासयत्, अग्रासयताम्, अग्रासयन्, अग्रासयः, अग्रासयतम्, अग्रासयत, अग्रासयम्, अग्रासयाव, अग्रासयाम। आत्मनेपदपक्षे अग्रासयत, अग्रासयेताम्, अग्रासयन्त, अग्रासयथाः, अग्रासयेथाम्, अग्रासयध्वम्, अग्रासये, अग्रासयावहि, अग्रासयामहि। विधिलिङ्गि परस्मैपदपक्षे ग्रासयेत, ग्रासयेतां, ग्रासयेयुः, ग्रासयेः, ग्रासयेतं, ग्रासयेत, ग्रासयेयं, ग्रासयेव, ग्रासयेम। आत्मनेपदपक्षे ग्रासयेत, ग्रासयेयातां, ग्रासयेरन्, ग्रासयेथाः, ग्रासयेयाथां, ग्रासयेध्वं, ग्रासयेय, ग्रासयेवहि, ग्रासयेमहि।
आशीर्लिङ्गि परस्मैपदपक्षे ग्रास्यात् ग्रास्यास्तां ग्रास्यासुः ग्रास्याः ग्रास्यास्तं ग्रास्यास्त ग्रास्यासं ग्रास्यास्व ग्रास्यास्म आत्मनेपदपक्षे ग्रासयीषीष्ठ ग्रासयीषीयास्तां ग्रासयीषीरन् ग्रासयीषीष्ठाः ग्रासयीषीयास्तां ग्रासयीषीढ्वं ग्रासयीषीय ग्रासयीषीवहि ग्रासयीषीमहि लुङि परस्मैपदपक्षे अजिग्रसत् अजिग्रसदाम् अजिग्रसन् अजिग्रसः अजिग्रसतम् अजिग्रसत अजिग्रसम् अजिग्रसाव अजिग्रसाम आत्मनेपदपक्षे अजिग्रसद अजिग्रसेताम् अजिग्रसन्त अजिग्रसथाः अजिग्रसेथाम् अजिग्रसध्वम् अजिग्रसे अजिग्रसाभिः अजिग्रसामहि लृङि परस्मैपदपक्षे अग्रासयिष्यत् अग्रासयिष्यताम् अग्रासयिष्यन् अग्रासयिष्यः अग्रासयिष्यतम् अग्रासयिष्यत अग्रासयिष्यम् अग्रासयिष्याव अग्रासयिष्याम आत्मनेपदपक्षे अग्रासयिष्यत अग्रासयिष्येताम् अग्रासयिष्यन्त अग्रासयिष्यथाः अग्रासयिष्येथाम् अग्रासयिष्यध्वम् अग्रासयिष्ये अग्रासयिष्यावहि अग्रासयिष्यामहि ग्रासयति फलमिति उक्त्वा नाम सकर्मकत्वमस्य वर्तते इति भावः अतः इतः अग्रे इदानीम् आस्वदः सकर्मकात् इति नाम सकर्मकादेव णिच् भवति श्वतधातोः पूर्वम् इति स्मर्तव्यं सम्यक् अस्तु पुषधारणे पोषयति आभरणं धारणार्थे अस्ति अयमपि सकर्मकः अतः अत्रापि णिच् भविष्यति लटि परस्मैपदपक्षे नाम णिचि परतः लघुपदगुणे च सति पोषयति धातुः भवति तस्य परस्मैपदपक्षे पोषयति पोषयतः पोषयन्ति पोषयसि पोषयत्थः पोषयथः पोषयामि पोषयावः पोषयामः आत्मनेपदपक्षे पोषयते पोषयते पोषयन्ते पोषयसे पोषयेथे पोषयध्वे पोषये पोषयावहे पोषयामहे लिटि परस्मैपदपक्षे पोषयाञ्चकार पोषयाञ्चकृतुः पोषयाञ्चक्रुः पोषयाञ्चकर्थ पोषयाञ्चकृतुः पोषयाञ्चक्र पोषयाञ्चकार पोषयाञ्चकर पोषयाञ्चकृव पोषयाञ्चकृम भुवि लिटि पोषयां बभूव पोषयां बभूवतुः पोषयां बभूवुः पोषयां बभूविध पोषयां बभूवथुः पोषयां बभूव पोषयां बभूव पोषयां बभूविव पोषयां बभूविम असिलिटि पोषयामास पोषयामासतुः पोषयामासुः पोषयामासिथ पोषयामासथुः पोषयामास पोषयामास पोषयामासिव पोषयामासिम लुटि परस्मैपदपक्षे पोषयिता पोषयितारौ पोषयितारः पोषयितासि पोषयितास्थः पोषयितास्थ पोषयितास्मि पोषयितास्वः पोषयितास्मः आत्मनेपदपक्षे पोषयिता पोषयितारौ पोषयितारः पोषयितासे पोषयितासाथे पोषयिताध्वे पोषयिताहे पोषयितास्वहे पोषयितास्महे लृटि परस्मैपदपक्षे पोषयिष्यति पोषयिष्यतः पोषयिष्यन्ति पोषयिष्यसि पोषयिष्यथः पोषयिष्यथ पोषयिष्यामि पोषयिष्यावः पोषयिष्यामः आत्मनेपदपक्षे पोषयिष्यते पोषयिष्येते पोषयिष्यन्ते पोषयिष्यसे पोषयिष्येथे पोषयिष्यध्वे पोषयिष्ये पोषयिष्यावहे पोषयिष्यामहे ततः अनन्तरं लोटि परस्मैपदपक्षे पोषयतु पोषयतात् पोषयतां पोषयन्तु पोषय पोषयतात् पोषयतं पोषयत पोषयाणि पोषयाव पोषयाम आत्मनेपदपक्षे पोषयतां पोषयेतां पोषयन्तां पोषयस्व पोषयेतां पोषयध्वं पोषयै पोषयावहै पोषयामहै लङि परस्मैपदपक्षे अपोषयत् अपोषयताम् अपोषयन् अपोषयः अपोषयतम् अपोषयत अपोषयम् अपोषयाव अपोषयाम आत्मनेपदपक्षे अपोषयत अपोषयेताम् अपोषयन्त अपोषयथः अपोषयेथाम् अपोषयध्वम् अपोषये अपोषयावहि अपोषयामहि विधिलिङि परस्मैपदपक्षे पोषयेत् पोषयेतां पोषयेयुः पोषयेः पोषयेतं पोषयेत पोषयेयं पोषयेव पोषयेम आत्मनेपदपक्षे पोषयेत पोषयेयातां पोषयेरन् पोषयेथाः पोषयेयाथां पोषयेध्वं पोषयेय पोषयेवहि पोषयेमहि आशीर्लिङि परस्मैपदपक्षे पोष्यात् पोष्यास्तां पोष्यासुः पोष्याः पोष्यास्तं पोष्यास्त पोष्यासं पोष्यास्व पोष्यास्म आत्मनेपदपक्षे पोषयीषीष्ट पोषयीषीयास्तां पोषयीषीरन् पोषयीषीष्ठाः पोषयीषीयास्थां पोषयीषीढ्वं पोषयीषीय पोषयीषीवहि पोषयीषीमहि
लुङि परस्मैपदपक्षे अपूपुषत् अपूपुषताम् अपूपुषन् अपूपुषः अपूपुषतम् अपूपुषता अपूपुषम् अपूपुषाव अपूपुषाम आत्मनेपदपक्षे अपूपुषता अपूपुषेताम् अपूपुषन्त अपूपुषथाः अपूपुषेथाम् अपूपुषध्वम् अपूपुषे अपूपुषावहि अपूपुषामहि। लृङि परस्मैपदपक्षे अपोषयिष्यत् अपोषयिष्यताम् अपोषयिष्यन् अपोषयिष्यः अपोषयिष्यतम् अपोषयिष्यत अपोषयिष्यम् अपोषयिष्याव अपोषयिष्याम आत्मनेपदपक्षे अपोषयिष्यत अपोषयिष्येताम् अपोषयिष्यन्त अपोषयिष्यथाः अपोषयिष्येथाम् अपोषयिष्यध्वम् अपोषयिष्ये अपोषयिष्यावहि अपोषयिष्यामहि। ततः अग्रे धातुः भवति दलविदारणे दालयति इति अस्ति। अयमपि सकर्मकः, अतः दालयति इति रूपम् उक्तवान्। परस्मैपदपक्षे लटि दालयति दालयतः दालयन्ति दालयसि दालयथः दालयथ दालयामि दालयावः दालयामः। आत्मनेपदपक्षे दालयते दालयेते दालयन्ते दालयसे दालयेथे दालयध्वे दालये दालयावहे दालयामहे। लिटि परस्मैपदपक्षे दालयाञ्चकार दालयाञ्चक्रतुः दालयाञ्चक्रुः दालयाञ्चकर्थ दालयाञ्चक्रतुः दालयाञ्चक्र दालयाञ्चकार दालयाञ्चकर दालयाञ्चकृप दालयाञ्चकृम। भुविलिटि दालयाम्बभुव दालयाम्बभुवतुः दालयाम्बभूवुः दालयाम्बभूविथ दालयाम्बभूवथुः दालयाम्बभूव दालयाम्बभुव दालयाम्बभूविव दालयाम्बभूविम। लिटि असि असि लिटि दालयामास दालयामासतुः दालयामासुः दालयामासिथ दालयामासथुः दालयामास दालयामास दालयामासिव दालयामासिम। ततः आत्मनेपदपक्षे दालयाञ्चक्रे दालयाञ्चक्राते दालयाञ्चक्रिरे दालयाञ्चकृषे दालयाञ्चक्राथे दालयाञ्चकृड्वे दालयाञ्चक्रे दालयाञ्चकृवहे दालयाञ्चकृमहे। लुटि परस्मैपदपक्षे दालयिता दालयितारौ दालयितारः दालयितासि दालयितास्थः दालयितास्थ दालयितास्मि दालयितास्वः दालयितास्मः। आत्मनेपदपक्षे दालयिता दालयितारौ दालयितारः दालयितासे दालयितासाथे दालयिताध्वे दालयिताहे दालयितास्वहे दालयितास्महे। लृटि परस्मैपदपक्षे दालयिष्यति दालयिष्यतः दालयिष्यन्ति दालयिष्यसि दालयिष्यथः दालयिष्यथः दालयिष्यामि दालयिष्यावः दालयिष्यामः। आत्मनेपदपक्षे दालयिष्यते दालयिष्येते दालयिष्यन्ते दालयिष्यसे दालयिष्येथे दालयिष्यध्वे दालयिष्ये दालयिष्यावहे दालयिष्यामहे। लोटि परस्मैपदपक्षे दालयतु दालयतात् दालयतां दालयन्तु दालय दालयतात् दालयतां दालयत दालयानि दालयाव दालयाम। आत्मनेपदपक्षे दालयतां दालयेतां दालयन्तां दालयस्व दालयेथां दालयध्वं दालयै दालयावहै दालयामहै। लङि परस्मैपदपक्षे अदालयत् अदालयताम् अदालयन् अदालयः अदालयतम् अदालयत अदालयम् अदालयाव अदालयाम। आत्मनेपदपक्षे अदालयत अदालयेताम् अदालयन्त अदालयथाः अदालयेथाम् अदालयध्वम् अदालये अदालयावहि अदालयामहि। विधिलिङि परस्मैपदपक्षे दालयेत् दालयेतां दालयेयुः दालयेः दालयेतं दालयेत दालयेयं दालयेव दालयेम। आत्मनेपदपक्षे दालयेत दालयेयातां दालयेरन् दालयेथाः दालयेयाथां दालयेध्वं दालयेय दालयेवहि दालयेमहि। आशीर्लिङि परस्मैपदपक्षे दाल्यात् दाल्यास्तां दाल्यासुः दाल्याः दाल्यास्तं दाल्यास्त दाल्यासं दाल्यास्व दाल्यास्म। आत्मनेपदपक्षे दालयीषीष्ट दालयीषीयास्तां दालयीषीरन् दालयीषीष्ठाः दालयीषीयास्तां दालयीषीढ्वम् दालयीषीय दालयीषीवहि दालयीषीमहि। ततः लुङि परस्मैपदपक्षे अदीदलत् अदीदले अदीदलत् अदीदलेत् अदीदलत् अदीदलत् अदीदलताम् अदीदलन् अदीदलः अदीदलेताम् अदीदलन्त अदीदलः अदीदले अदीदलतम् अदीदलत अदीदलम् अदीदलाव अदीदलाम। आत्मनेपदपक्षे अदीदलत अदीदलेताम् अदीदलन्त अदीदलथाः अदीदलेथाम् अदीदलध्वम् अदीदले अदीदलावहि अदीदलामहि। ततः लृङि परस्मैपदपक्षे अदालयिष्यत् अदालयिष्यताम् अदालयिष्यन् अदालयिष्यः अदालयिष्यतम् अदालयिष्यत अदालयिष्यम् अदालयिष्याव अदालयिष्याम। आत्मनेपदपक्षे
अदालयिष्यत अदालयिष्येताम् अदालयिष्यन्त अदालयिष्यथाः अदालयिष्येथाम् अदालयिष्यध्वन् अदालयिष्ये अदालयिष्यावहि अदालयिष्यामहि। इदानीमग्रे भाषार्थाः प्रायशः एकविंशतिः धातवः वर्तन्ते। पश्यन्तु, पटपुटलुट नैव 31 धातवः सन्ति। तत्र व्याख्याता कथयति, पश्यन्तु, पटपुटे इति 31 धातवः आद्याः। अस्तु, आदौ धातून् पठामः, ततः पश्यामः। पटपुटलुट तुजि मिजि पिजि लुजि भजि लघि त्रसि पिसि कुसि दशि कुशि घट घटि बृहि बर्ह वल्ह गुप धूप विच्छ चीव पुथलो कृलो चृणद कूप तर्क वृतु वृद्धु भाषार्थाः। एवं खलु? कथयति 31, व्याख्याता कथयति 31 धातवः आद्यास्त्रयष्टान्ताः, नाम आद्याः त्रयः अत्र टकारान्ताः सन्ति इति भावः। आद्यद्वितीयौ पवर्गप्रथमादि, नाम पवर्गादि स्तः, पकारादि स्तः आद्यौ द्वितीयौ, आद्यः द्वितीयश्च। ततः चतुर्थाद्या एकादश इदितः। चतुर्थात् धातोः आरभ्य 11 धातवः इदितः सन्ति। इकारः इति येषां। त्रिसिपिसि इदुपधौ, अदुपधौ इत्येके, केचन अदुपधत्वेनापि पठन्ति। 16 इदितौ, 16 17 इदित् वर्तते। अलुलोकत् अलुलोचताम्। अस्तु, अग्रे रूपाणि कानिचन दत्तानि सन्ति, तानि वयं द्रक्ष्यामः। आदौ क्रमशः अत्र वयं रूपाणि वदामः। तत्र णिचि उपधः वृद्धौ च पट इत्यस्य पाटि इति जायते धातुः। एवं किल? अतः परस्मैपदपक्षे भाषार्थकाः एते सन्ति खलु, अतः कृत्वा सकर्मकत्वम् येषां वर्तते। अतः परस्मैपदपक्षे लटि पाठयति, पाठयतः, पाठयन्ति, पाठयसि, पाठयथः, पाठयथ, पाठयामि, पाठयावः, पाठयामः। ततः आत्मनेपदपक्षे पाठयेते, पाठयेते, पाठयन्ते, पाठयसे, पाठयेथे, पाठयध्वे, पाठये, पाठयावहे, पाठयामहे। लिट्लकारे परस्मैपदपक्षे पाठयाञ्चकार, पाठयाञ्चक्रतुः, पाठयाञ्चक्रुः, पाठयाञ्चकर्थ, पाठयाञ्चक्रतुः, पाठयाञ्चक्र, पाठयाञ्चकार, पाठयाञ्चक्र, पाठयाञ्चकृव, पाठयाञ्चकृम। भुवि लिटि पाठयां बभूव, पाठयां बभूवतुः, पाठयां बभूवुः, पाठयां बभूविधः, पाठयां बभूवथुः, पाठयां बभूव, पाठयां बभूव, पाठयां बभूविव, पाठयां बभूविम। असि लिटि पाठयामास, पाठयामासतुः, पाठयामासुः, पाठयामासिथ, पाठयामासथुः, पाठयामास, पाठयामास, पाठयामासिव, पाठयामासिम। ततः आत्मनेपदपक्षे तत्र पाठयाञ्चक्रे, पाठयाञ्चक्राते, पाठयाञ्चक्रिरे, पाठयाञ्चकृषे, पाठयाञ्चक्राथे, पाठयाञ्चकृड्वे, पाठयाञ्चक्रे, पाठयाञ्चकृभे, पाठयाञ्चकृमहे। भुवः भुवि लिटि नैव, तत्तु जातं। लुटि परस्मैपदपक्षे पाठयिता, पाठयितारौ, पाठयितारः, पाठयितासे, पाठयितासाथे, पाठयिताद्वे, पाठयिताहे, पाठयितास्वहे, पाठयितास्महे। नैव परस्मैपदपक्षे आदौ वक्तव्यानि खलु। पाठयिता, पाठयितारौ, पाठयितारः, पाठयितासि, पाठयितास्थः, पाठयितास्थ, पाठयितास्मि, पाठयितास्वः, पाठयितास्मः। आत्मनेपदपक्षे पाठयिता, पाठयितारौ, पाठयितारः, पाठयितासि, पाठयितासे, पाठयितासाथे, पाठयिताद्वे, पाठयिताहे, पाठयितास्वहे, पाठयितास्महे। ततः लृटि परस्मैपदपक्षे पाठयिता, पाठयितारौ, पाठयितारः, पाठयितासे, पाठयितासाथे, पाठयिताद्वे, पाठयिताहे, पाठयितास्वहे, पाठयितास्महे। आत्मनेपदपक्षे
पाठयिष्यते पाठयिष्यते पाठयिष्यन्ते पाठयिष्यसे पाठयिष्येथे पाठयिष्यद्भे पाठयिष्ये पाठयिष्यावहे पाठयिष्यामहे। लोटि परस्मैपदपक्षे पाठयतु पाठयतात् पाठयतां पाठयन्तु पाठय पाठयतात् पाठयतं पाठयत पाठयानि पाठयाव पाठयाम। आत्मनेपदपक्षे पाठयतां पाठयेतां पाठयन्तां पाठयस्व पाठयेथां पाठयध्वं पाठयै पाठयावहै पाठयामहै। लङि परस्मैपदपक्षे अपाठयत् अपाठयताम् अपाठयन् अपाठयः अपाठयतम् अपाठयत अपाठयम् अपाठयाव अपाठयाम। आत्मनेपदपक्षे अपाठयत अपाठयेताम् अपाठयन्त अपाठयथाः अपाठयेथाम् अपाठयध्वम् अपाठये अपाठयावहि अपाठयामहि। विधिलिङि पाठयेत पाठयेयातां पाठयेरन् पाठयेथाः पाठयेयाथां पाठयेध्वं पाठयेय पाठयेवहि पाठयेमहि। आशीलिङि पाठ्यात् पाठ्यास्तां पाठ्यासुः पाठ्याः पाठ्यास्तं पाठ्यास्त पाठ्यासं पाठ्यास्व पाठ्यास्म। आत्मनेपदपक्षे पाठयिषीष्ट पाठयिषीयास्तां पाठयिषीरन् पाठयिषीष्ठाः पाठयिषीयास्तां पाठयिषीढ्वं पाठयिषीय पाठयिषीवहि पाठयिषीमहि। लुङि अपीपठत् अपीपठे पठताम् अपीपठन् अपीपठः अपीपठतम् अपीपठत अपीपठम् अपीपठाव अपीपठाम। आत्मनेपदपक्षे अपीपठत अपीपठेताम् अपीपठन्त अपीपठथाः अपीपठेथाम् अपीपठध्वम् अपीपठे अपीपठावहि अपीपठामहि। लृङि परस्मैपदपक्षे अपाठयिष्यत् अपाठयिष्यताम् अपाठयिष्यन् अपाठयिष्यः अपाठयिष्यतम् अपाठयिष्यत अपाठयिष्यम् अपाठयिष्याव अपाठयिष्याम। आशीलिङि अपाठयिष्यत अपाठयिष्येताम् अपाठयिष्यन्त अपाठयिष्यथाः अपाठयिष्येथाम् अपाठयिष्यध्वम् अपाठयिष्ये अपाठयिष्यावहि अपाठयिष्यामहि इति एतद्धातुगताः विशेषाः भवन्ति। अग्रे धातुः वर्तते पुट इति। अत्र तदेव णिचि लिटि च णिचि लघुपदगुणे च पोटयति इति रूपं दत्तमस्ति। मूले अपि अग्रे पाठयति इति एकं रूपं तदनन्तरं पोटयति इति अपरं रूपमपि प्रदत्तं वर्तते। अतः रूपाणि अस्य वदामः। तत्र पोटयति पोटयतः पोटयन्ति पोटयसि पोटयथः पोटयथ पोटयामि पोटयावः पोटयामः। आत्मनेपदपक्षे पोटयते पोटयेते पोटयन्ते पोटयसे पोटयथे पोटयेथे पोटयध्वे पोटये पोटयावहे पोटयामहे। ततः लिटि परस्मैपदपक्षे पोटयाञ्चकार पोटयाञ्चक्रतुः पोटयाञ्चक्रुः पोटयाञ्चकर्थ पोटयाञ्चकृतुः पोटयाञ्चक्र पोटयाञ्चकार पोटयाञ्चकृव पोटयाञ्चकृम। भुवि लिटि पोटयां बभूव पोटयां बभूवतुः पोटयां बभूवुः पोटयां बभूविथ पोटयां बभूवथुः पोटयां बभूव पोटयां बभूव पोटयां बभूविव पोटयां बभूविम। असि लिटि पोटयामास पोटयामासतुः पोटयामासुः पोटयामासिथ पोटयामासथुः पोटयामास पोटयामास पोटयामासिव पोटयामासिम। लुटि परस्मैपदपक्षे पोटयिता पोटयितारौ पोटयितारः पोटयितासे पोटयितासाथे पोटयिताध्वे पोटयिताहे पोटयितास्वहे पोटयितास्महे। लृटि परस्मैपदपक्षे लुटि परस्मैपदपक्षे पोटयिता पोटयितारौ पोटयितारः पोटयितासे पोटयितासाथे पोटयिताध्वे पोटयिताहे पोटयितास्वहे पोटयितास्महे। लृटि परस्मैपदपक्षे पोटयिष्यति पोटयिष्यतः पोटयिष्यन्ति पोटयिष्यसि पोटयिष्यथः पोटयिष्यथ पोटयिष्यामि पोटयिष्यावः पोटयिष्यामः। आत्मनेपदपक्षे पोटयिष्यते पोटयिष्येते पोटयिष्यन्ते पोटयिष्यसे पोटयिष्येथे पोटयिष्यध्वे पोटयिष्ये पोटयिष्यावहे पोटयिष्यामहे। लोटि परस्मैपदपक्षे पोटयतु पोटयतात् पोटयतां पोटयन्तु पोटय पोटयतात् पोटयतं पोटयत पोटयानि पोटयाव पोटयाम। आत्मनेपदपक्षे पोटयतां पोटयेतां पोटयन्तां पोटयस्व पोटयेथां पोटयध्वं पोटयै पोटयावहै पोटयामहै।
लङि परस्मैपदपक्षे अपोटयत् अपोटयताम् अपोटयन् अपोटयः अपोटयतम् अपोटयत अपोटयम् अपोटयाव अपोटयाम आत्मनेपदपक्षे अपोटयत अपोटयते अपोटयेताम् अपोटयन्त अपोटयत्थाः अपोटयेथाम् अपोटयध्वम् अपोटये अपोटयावहि अपोटयामहि विधिलिङ्गि परस्मैपदपक्षे पोटयेत् पोटयेताम् पोटयेयुः पोटयेः पोटयेतं पोटयेत पोटयेयं पोटयेव पोटयेम आत्मनेपदपक्षे पोटयेत पोटयेयातां पोटयेरन् पोटयेथाः पोटयेयाथां पोटयेध्वं पोटयेय पोटयेवहि पोटयेमहि आशीर्लिङ्गि परस्मैपदपक्षे पोट्यात् पोट्यास्तां पोट्यासुः पोट्याः पोट्यास्तं पोट्यास्त पोट्यासं पोट्यास्व पोट्यास्म आत्मनेपदपक्षे पोटयीषीष्ट पोटयीषीयास्तां पोटयीषीरन् पोटयीषीष्ठाः पोटयीषीयास्थां पोटयीषीढ्वं पोटयीषीय पोटयीषीवहि पोटयीषीमहि लुङि परस्मैपदपक्षे अपूपुटत् अपूपुटताम् अपूपुटन् अपूपुटः अपूपुटतम् अपूपुटत अपूपुटम् अपूपुटाव अपूपुटाम आत्मनेपदपक्षे अपूपुटत अपूपुटेताम् अपूपुटन्त अपूपुटथाः अपूपुटेथाम् अपूपुटध्वम् अपूपुटे अपूपुटावहि अपूपुटामहि लृङि परस्मैपदपक्षे अपोटयिष्यत् अपोटयिष्यताम् अपोटयिष्यन् अपोटयिष्यः अपोटयिष्यतम् अपोटयिष्यत अपोटयिष्यम् अपोटयिष्याव अपोटयिष्याम आत्मनेपदपक्षे अपोटयिष्यत अपोटयिष्येताम् अपोटयिष्यन्त अपोटयिष्यथाः अपोटयिष्येथाम् अपोटयिष्यध्वम् अपोटयिष्ये अपोटयिष्यावहि अपोटयिष्यामहि तदनन्तरम् अग्रे धातुः वर्तते लुट अस्य णिचि लघुपदगुणे च सति लोटि इति धातुः भवति अस्य लटि परस्मैपदपक्षे लोटयति लोटयतः लोटयन्ति लोटयसि लोटयत्थः लोटयथ लोटयामि लोटयावः लोटयामः आत्मनेपदपक्षे लोटयते लोटयेते लोटयन्ते लोटयसे लोटयेथे लोटयध्वे लोटये लोटयावहे लोटयामहे लिटि परस्मैपदपक्षे लोटयाञ्चकार लोटयाञ्चक्रतुः लोटयाञ्चक्रुः लोटयाञ्चकर्थ लोटयाञ्चक्रतुः लोटयाञ्चक्र लोटयाञ्चकार लोटयाञ्चकर लोटयाञ्चकृव लोटयाञ्चकृम ततः भुवि लिटि लोटयां बभूव लोटयां बभूवतुः लोटयां बभूवुः लोटयां बभूविथ लोटयां बभूवथुः लोटयां बभूव लोटयां बभूव लोटयां बभूविव लोटयां बभूविम असिलिटि लोटयामास लोटयामासतुः लोटयामासुः लोटयामासिथ लोटयामासथुः लोटयामास लोटयामास लोटयामासिव लोटयामासिम आत्मनेपदपक्षे लोटयाञ्चक्रे लोटयाञ्चक्राते लोटयाञ्चक्रिरे लोटयाञ्चकृषे लोटयाञ्चक्राथे लोटयाञ्चकृड्भे लोटयाञ्चक्रे लोटयाञ्चकृभे लोटयाञ्चकृमहे लुटि परस्मैपदपक्षे लोटयिता लोटयितारौ लोटयितारः लोटयितासि लोटयितास्थः लोटयितास्थ लोटयितास्मि लोटयितास्वः लोटयितास्मः आत्मनेपदपक्षे लोटयिता लोटयितारौ लोटयितारः लोटयितासे लोटयितासाथे लोटयिताद्वे लोटयिताहे लोटयितास्वहे लोटयितास्महे ततः लृटि परस्मैपदपक्षे लोटयिष्यति लोटयिष्यतः लोटयिष्यन्ति लोटयिष्यसि लोटयिष्यथः लोटयिष्यथ लोटयिष्यामि लोटयिष्यावः लोटयिष्यामः आत्मनेपदपक्षे लोटयिष्यते लोटयिष्येते लोटयिष्यन्ते लोटयिष्यसे लोटयिष्येथे लोटयिष्यध्वे लोटयिष्ये लोटयिष्यावहे लोटयिष्यामहे ततः लोटि परस्मैपदपक्षे लोटयतु लोटयतात् लोटयतां लोटयन्तु लोटय लोटयतात् लोटयतं लोटयत लोटयानि लोटयाव लोटयाम आत्मनेपदपक्षे लोटयतां लोटयेतां लोटयन्तां लोटयस्व लोटयेथां लोटयध्वं लोटयै लोटयावहै लोटयामहै लङि परस्मैपदपक्षे अलोटयत् अलोटयताम् अलोटयन् अलोटयः अलोटयतम् अलोटयत अलोटयम् अलोटयाव अलोटयाम आत्मनेपदपक्षे
अलोटयत अलोटयेताम् अलोटयन्त अलोटयथाः अलोटयेथाम् अलोटयध्वम् अलोटये अलोटयावहि अलोटयामहि। विधिलिङ्गि परस्मैपदपक्षे लोटयेत् लोटयेतां लोटयेयुः लोटयेथाः लोटयेः लोटयेतं लोटयेत लोटयेयं लोटयेव लोटयेम। आत्मनेपदपक्षे लोटयेत लोटयेयातां लोटयेरन् लोटयेथाः लोटयेयाथां लोटयेध्वं लोटयेय लोटयेवहि लोटयेमहि। आशीलिङ्गि परस्मैपदपक्षे लोट्यात् लोट्यास्तां लोट्यासुः लोट्याः लोट्यास्तं लोट्यास्त लोट्यासं लोट्यास्व लोट्यास्म। आत्मनेपदपक्षे लोटयीषीष्ट लोटयीषीयास्तां लोटयीषीरन् लोटयीषीष्ठाः लोटयीषीयास्तां लोटयीषीध्वं लोटयीषीय लोटयीषीवहि लोटयीषीमहि। ततः लङि परस्मैपदपक्षे अलूलुटत् अलूलुटताम् अलूलुटन् अलूलुटः अलूलुटतम् अलूलुटत अलूलुटम् अलूलुटाव अलूलुटाम। आत्मनेपदपक्षे अलूलुटत अलूलुटेताम् अलूलुटन्त अलूलुटथाः अलूलुटेथाम् अलूलुटध्वम् अलूलुटे अलूलुटावहि अलूलुटामहि। लृङि परस्मैपदपक्षे अलोटयिष्यत् अलोटयिष्यताम् अलोटयिष्यन् अलोटयिष्यः अलोटयिष्यतम् अलोटयिष्यत अलोटयिष्यम् अलोटयिष्याव अलोटयिष्याम। ततः आत्मनेपदपक्षे अलोटयिष्यत अलोटयिष्येताम् अलोटयिष्यन्त अलोटयिष्यथाः अलोटयिष्येथाम् अलोटयिष्यध्वम् अलोटयिष्ये अलोटयिष्यावहि अलोटयिष्यामहि। तदनन्तरम् अग्रे धातुः भवति तुजि। अयमपि भाषार्थकः। मूले पाटयति पोटयति लोटयति तुञ्जयति तुञ्जति इति एव रूपद्वयं दत्तमस्ति। तुञ्जयति तुञ्जति नाम इदित्करणं णिचः पाक्षिकत्वे लिङ्गम्। अतः अस्तु आदौ णिच् पक्षे वदामः। तत्र णिचि नुमि च तुञ्जि इति धातुः सम्पद्यते। अस्य लटि परस्मैपदपक्षे णिचि तुञ्जयति तुञ्जयतः तुञ्जयन्ति तुञ्जयसि तुञ्जयथः तुञ्जयथ तुञ्जयामि तुञ्जयावः तुञ्जयामः। आत्मनेपदपक्षे तुञ्जयते तुञ्जयेते तुञ्जयन्ते तुञ्जयसे तुञ्जयेथे तुञ्जयध्वे तुञ्जये तुञ्जयावहे तुञ्जयामहे। लिटि परस्मैपदपक्षे तुञ्जयाञ्चकार तुञ्जयाञ्चकृतुः तुञ्जयाञ्चक्रुः तुञ्जयाञ्चकर्थ तुञ्जयाञ्चकृद्धुः तुञ्जयाञ्चक्र तुञ्जयाञ्चकार तुञ्जयाञ्चकर तुञ्जयाञ्चकृव तुञ्जयाञ्चकृम। लिटि भुवि भुवि लिटि तुञ्जयां बभूव तुञ्जयां बभूवतुः तुञ्जयां बभूवुः तुञ्जयां बभूविथ तुञ्जयां बभूवथुः तुञ्जयां बभूव तुञ्जयां बभूव तुञ्जयां बभूविव तुञ्जयां बभूविम। असिलिटि तुञ्जयामास तुञ्जयामासतुः तुञ्जयामासुः तुञ्जयामासिथ तुञ्जयामासथुः तुञ्जयामास तुञ्जयामास तुञ्जयामासिव तुञ्जयामासिम। आत्मनेपदपक्षे तुञ्जयाञ्चक्रे तुञ्जयाञ्चक्राते तुञ्जयाञ्चक्रिरे तुञ्जयाञ्चकृषे तुञ्जयाञ्चक्राथे तुञ्जयाञ्चकृड्भे तुञ्जयाञ्चक्रे तुञ्जयाञ्चकृवहे तुञ्जयाञ्चकृमहे। लुटि परस्मैपदपक्षे तुञ्जयिता तुञ्जयितारौ तुञ्जयितारः तुञ्जयितासे तुञ्जयितासि तुञ्जयितासा तुञ्जयितास्थः तुञ्जयितास्था तुञ्जयितास्मि तुञ्जयितास्वः तुञ्जयितास्मः। आत्मनेपदपक्षे तुञ्जयिता तुञ्जयितारौ तुञ्जयितारः तुञ्जयितासे तुञ्जयितासाथे तुञ्जयिताद्वे तुञ्जयिताहे तुञ्जयितास्वहे तुञ्जयितास्महे। लृटि परस्मैपदपक्षे तुञ्जयिष्यति तुञ्जयिष्यतः तुञ्जयिष्यन्ति तुञ्जयिष्यसि तुञ्जयिष्यत्थः तुञ्जयिष्यथ तुञ्जयिष्यामि तुञ्जयिष्यावः तुञ्जयिष्यामः। आत्मनेपदपक्षे तुञ्जयिष्यते तुञ्जयिष्येते तुञ्जयिष्यन्ते तुञ्जयिष्यसे तुञ्जयिष्येथे तुञ्जयिष्यद्भे तुञ्जयिष्ये तुञ्जयिष्यावहे तुञ्जयिष्यामहे। ततः लोटि परस्मैपदपक्षे तुञ्जयतु तुञ्जयतात् तुञ्जयतां तुञ्जयन्तु तुञ्जय तुञ्जयतात् तुञ्जयतं तुञ्जयत तुञ्जयानि तुञ्जयाव तुञ्जयाम। आत्मनेपदपक्षे तुञ्जयतां तुञ्जयेतां तुञ्जयन्तां तुञ्जयस्व तुञ्जयेथां तुञ्जयध्वं तुञ्जयै तुञ्जयावहै तुञ्जयामहि। ततः लङि परस्मैपदपक्षे अतुञ्जयत् अतुञ्जयताम् अतुञ्जयन् अतुञ्जयः अतुञ्जयतम् अतुञ्जयत अतुञ्जयम् अतुञ्जयाव अतुञ्जयाम। आत्मनेपदपक्षे
अतुञ्जयत अतुञ्जयेताम् अतुञ्जयन्त अतुञ्जयथाः अतुञ्जयेथाम् अतुञ्जयध्वम् अतुञ्जये अतुञ्जयावहि अतुञ्जयामहि विधिलिङ्गि परस्मैपदपक्षे तुञ्जयेत् तुञ्जयेतां तुञ्जयेयुः तुञ्जयेः तुञ्जयेतं तुञ्जयेत तुञ्जयेयं तुञ्जयेव तुञ्जयेम आत्मनेपदपक्षे तुञ्जयेत तुञ्जयेयातां तुञ्जयेरन् तुञ्जयेथाः तुञ्जयेयाथां तुञ्जयेध्वं तुञ्जयेय तुञ्जयेवहि तुञ्जयेमहि आशीर्लिङ्गि परस्मैपदपक्षे तुञ्ज्यात् तुञ्जास्तां तुञ्जासुः तुञ्जाः तुञ्जास्तं तुञ्जास्त तुञ्जासं तुञ्जास्व तुञ्जास्म आत्मनेपदपक्षे तुञ्जयीषीष्ठ तुञ्जयीषीयास्तां तुञ्जयीषीरन् तुञ्जयीषीष्ठाः तुञ्जयीषीयास्थां तुञ्जयीषीढ्वं तुञ्जयीषीय तुञ्जयीषीवहि तुञ्जयीषीमहि लुङि परस्मैपदपक्षे अतुतुञ्जत् अतुतुञ्जताम् अतुतुञ्जन् अतुतुञ्जः अतुतुञ्जतम् अतुतुञ्जत अतुतुञ्जम् अतुतुञ्जाव अतुतुञ्जाम आत्मनेपदपक्षे अतुतुञ्जत अतुतुञ्जेताम् अतुतुञ्जन्त अतुतुञ्जथाः अतुतुञ्जेथाम् अतुतुञ्जध्वम् अतुतुञ्जे अतुतुञ्जावहि अतुतुञ्जामहि लृङि परस्मैपदपक्षे अतुञ्जयिष्यत् अतुञ्जयिष्यताम् अतुञ्जयिष्यन् अतुञ्जयिष्यः अतुञ्जयिष्यतम् अतुञ्जयिष्यत अतुञ्जयिष्यम् अतुञ्जयिष्याव अतुञ्जयिष्याम आत्मनेपदपक्षे अतुञ्जयिष्यत अतुञ्जयिष्येताम् अतुञ्जयिष्यन्त अतुञ्जयिष्यथाः अतुञ्जयिष्येथाम् अतुञ्जयिष्यध्वम् अतुञ्जयिष्ये अतुञ्जयिष्यावहि अतुञ्जयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। तदनन्तरम् अग्रे धातु नैव अस्य परस्मैपदपक्षे अपि अग्रे मूले रूपम् एकं दत्तमस्ति खलु, नाम णिजभावपक्षे तुञ्जति इति परस्मैपदपक्षेन णिजभावपक्षे, अतः अस्य रूपाणि वदामः। तुञ्जति तुञ्जतः तुञ्जन्ति तुञ्जसि तुञ्जत्थः तुञ्जथः तुञ्जामि तुञ्जावः तुञ्जामः लिटि तुतुञ्ज तुतुञ्जतुः तुतुञ्जुः तुतुञ्जिथ तुतुञ्जथुः तुतुञ्ज तुतुञ्ज तुतुञ्जिव तुतुञ्जिम ततः लुटि तुञ्जिता तुञ्जितारौ तुञ्जितारः तुञ्जितासि तुञ्जितास्थः तुञ्जितास्थ तुञ्जितास्मि तुञ्जितास्वः तुञ्जितास्मः लृटि तुञ्जिष्यति तुञ्जिष्यतः तुञ्जिष्यन्ति तुञ्जिष्यसि तुञ्जिष्यथः तुञ्जिष्यथः तुञ्जिष्यामि तुञ्जिष्यावः तुञ्जिष्यामः लोटि तुञ्जतु तुञ्जतात् तुञ्जतां तुञ्जन्तु तुञ्जतुञ्जतात् तुञ्जतं तुञ्जत तुञ्जानि तुञ्जाव तुञ्जाम लङि अतुञ्जत् अतुञ्जताम् अतुञ्जन् अतुञ्जः अतुञ्जतम् अतुञ्जत अतुञ्जम् अतुञ्जाव अतुञ्जाम विधिलिङि तुञ्जेत् तुञ्जेतां तुञ्जेयुः तुञ्जेः तुञ्जेतं तुञ्जेत तुञ्जेयं तुञ्जेव तुञ्जेम आशीर्लिङि तुञ्ज्यात् तुञ्ज्यास्तां तुञ्ज्यासुः तुञ्ज्याः तुञ्ज्यास्तं तुञ्ज्यास्त तुञ्ज्यासं तुञ्ज्यास्व तुञ्ज्यास्म लुङि अतुञ्जीत् अतुञ्जिष्टाम् अतुञ्जिषुः अतुञ्जीः अतुञ्जिष्टम् अतुञ्जिष्ट अतुञ्जिषम् अतुञ्जिष्व अतुञ्जिष्म लृङि अतुञ्जयिष्यत् अतुञ्जयिष्यताम् अतुञ्जयिष्यन् अतुञ्जयिष्यः नैव अतुञ्जिष्यत् अतुञ्जिष्यताम् अतुञ्जिष्यन् अतुञ्जिष्यः अतुञ्जिष्यतम् अतुञ्जिष्यत अतुञ्जिष्यम् अतुञ्जिष्याव अतुञ्जिष्याम इति णिजभावपक्षे रूपाणि भवन्ति। मूले उक्तम् एवं परेषां नाम अन्येषां धातूनामपि एवमेव भविष्यति इति भावः। अग्रे धातुः अस्ति मीजि भाषार्थकः एव अस्य णिचि नुमि मिञ्जि इति धातुः सिद्धः भवति। लटि परस्मैपदपक्षे मिञ्जयति मिञ्जयतः मिञ्जयन्ति मिञ्जयसि मिञ्जयथः मिञ्जयथ मिञ्जयामि मिञ्जयावः मिञ्जयामः आत्मनेपदपक्षे मिञ्जयते मिञ्जयेते मिञ्जयन्ते मिञ्जयसे मिञ्जयेथे मिञ्जयध्वे मिञ्जये मिञ्जयावहे मिञ्जयामहे ततः लिटि परस्मैपदपक्षे मिञ्जयाञ्चकार मिञ्जयाञ्चक्रतुः मिञ्जयाञ्चक्रुः मिञ्जयाञ्चकर्थ मिञ्जयाञ्चक्रतुः मिञ्जयाञ्चक्र मिञ्जयाञ्चकार मिञ्जयाञ्चकर मिञ्जयाञ्चकृप मिञ्जयाञ्चकृम ततः भुवि लिटि मिञ्जयां बभूव मिञ्जयां बभूवतुः मिञ्जयां बभूवुः मिञ्जयां बभूविथ मिञ्जयां बभूवतुः मिञ्जयां बभूव मिञ्जयां बभूव मिञ्जयां बभूविव मिञ्जयां बभूविम ततः असिलिटि मिञ्जयामास मिञ्जयामासतुः मिञ्जयामासुः मिञ्जयामासिथ मिञ्जयामासतुः मिञ्जयामास मिञ्जयामासिव मिञ्जयामासिम मिञ्जयामासिम मिञ्जयामासिव मिञ्जयामासिम आत्मनेपदपक्षे मिञ्जयाञ्चक्रे मिञ्जयाञ्चक्राते मिञ्जयाञ्चक्रिरे मिञ्जयाञ्चकृषे मिञ्जयाञ्चक्राथे मिञ्जयाञ्चकृड्भे मिञ्जयाञ्चक्रे मिञ्जयाञ्चकृवहे मिञ्जयाञ्चकृमहे लुटि परस्मैपदपक्षे मिञ्जयिता मिञ्जयितारौ मिञ्जयितारः मिञ्जयितासि मिञ्जयितास्थः मिञ्जयितास्थ मिञ्जयितास्मि मिञ्जयितास्वः मिञ्जयितास्मः
आत्मनेपदपक्षे मिञ्जयिता मिञ्जयितारो मिञ्जयितारः मिञ्जयितासे मिञ्जयितासाथे मिञ्जयिताध्वे मिञ्जयिताहे मिञ्जयितास्वहे मिञ्जयितास्महे लृटि परस्मैपदपक्षे मिञ्जयिष्यति मिञ्जयिष्यतः मिञ्जयिष्यन्ति मिञ्जयिष्यसि मिञ्जयिष्यथः मिञ्जयिष्यथः मिञ्जयिष्यामि मिञ्जयिष्यावः मिञ्जयिष्यामः आत्मनेपदपक्षे मिञ्जयिष्यते मिञ्जयिष्येते मिञ्जयिष्यन्ते मिञ्जयिष्यसे मिञ्जयिष्येते मिञ्जयिष्यध्वे मिञ्जयिष्ये मिञ्जयिष्यावहे मिञ्जयिष्यामहे ततः लोटि परस्मैपदपक्षे मिञ्जयतु मिञ्जयतात् मिञ्जयतां मिञ्जयन्तु मिञ्जय मिञ्जयतात् मिञ्जयतं मिञ्जयत मिञ्जयानि मिञ्जयाव मिञ्जयाम आत्मनेपदपक्षे मिञ्जयतां मिञ्जयेतां मिञ्जयन्तां मिञ्जयस्व मिञ्जयेथां मिञ्जयध्वं मिञ्जयै मिञ्जयावहै मिञ्जयामहै लङि परस्मैपदपक्षे अमिञ्जयत् अमिञ्जयताम् अमिञ्जयन् अमिञ्जयः अमिञ्जयतम् अमिञ्जयत अमिञ्जयम् अमिञ्जयाव अमिञ्जयाम आत्मनेपदपक्षे अमिञ्जयत अमिञ्जयेताम् अमिञ्जयन्त अमिञ्जयथाः अमिञ्जयेथाम् अमिञ्जयध्वम् अमिञ्जये अमिञ्जयावहि अमिञ्जयामहि विधिलिङि परस्मैपदपक्षे मिञ्जयेत् मिञ्जयेतां मिञ्जयेयुः मिञ्जयेः मिञ्जयेतं मिञ्जयेत मिञ्जयेयं मिञ्जयेव मिञ्जयेम ततः आत्मनेपदपक्षे मिञ्जयेत मिञ्जयेयातां मिञ्जयेरन् मिञ्जयेथाः मिञ्जयेयाथां मिञ्जयेध्वं मिञ्जयेय मिञ्जयेवहि मिञ्जयेमहि आशीलिङि परस्मैपदपक्षे मिञ्जात् मिञ्जास्तां मिञ्जासुः मिञ्जाः मिञ्जास्तं मिञ्जास्ता मिञ्जासं मिञ्जास्व मिञ्जास्म आत्मनेपदपक्षे मिञ्जयीषीष्ट मिञ्जयीषीयास्तां मिञ्जयीषीरन् मिञ्जयीषीष्ठाः मिञ्जयीषीयास्थां मिञ्जयीषीढ्वं मिञ्जयीषीय मिञ्जयीषीवहि मिञ्जयीषीमहि ततः लुङि परस्मैपदपक्षे अमिमिञ्जत् अमिमिञ्जताम् अमिमिञ्जन् अमिमिञ्जः अमिमिञ्जतम् अमिमिञ्जत अमिमिञ्जम् अमिमिञ्जाव अमिमिञ्जाम आत्मनेपदपक्षे अमिमिञ्जत अमिमिञ्जत् अमिमिञ्जत अमिमिञ्जेताम् अमिमिञ्जन्त अमिमिञ्जथाः अमिमिञ्जेथाम् अमिमिञ्जध्वम् अमिमिञ्जे अमिमिञ्जावहि अमिमिञ्जामहि लृङि परस्मैपदपक्षे अमिञ्जयिष्यत् अमिञ्जयिष्यताम् अमिञ्जयिष्यन् अमिञ्जयिष्यः अमिञ्जयिष्यतम् अमिञ्जयिष्यत अमिञ्जयिष्यम् अमिञ्जयिष्याव अमिञ्जयिष्याम आत्मनेपदपक्षे अमिञ्जयिष्यत अमिञ्जयिष्येताम् अमिञ्जयिष्यन्त अमिञ्जयिष्यथाः अमिञ्जयिष्येथाम् अमिञ्जयिष्यध्वम् अमिञ्जयिष्ये अमिञ्जयिष्यावहे अमिञ्जयिष्यावहि अमिञ्जयिष्यामहि णिजभावपक्षे मिञ्जति मिञ्जतः मिञ्जन्ति मिञ्जसि मिञ्जथः मिञ्जथ मिञ्जामि मिञ्जावः मिञ्जामः इति लिटि मिमिञ्ज मिमिञ्जतुः मिमिञ्जुः मिमिञ्जिथ मिमिञ्जथुः मिमिञ्ज मिमिञ्ज मिमिञ्जिव मिमिञ्जिम इति लिटि लुटि मिञ्जिता मिञ्जितारो मिञ्जितारः मिञ्जितासि मिञ्जितास्थः मिञ्जितास्थ मिञ्जितास्मि मिञ्जितास्वः मिञ्जितास्मः ततः लृटि मिञ्जिष्यति मिञ्जिष्यतः मिञ्जिष्यन्ति मिञ्जिष्यसि मिञ्जिष्यथः मिञ्जिष्यथ मिञ्जिष्यामि मिञ्जिष्यावः मिञ्जिष्यामः लोटि मिञ्जतु मिञ्जतात् मिञ्जतां मिञ्जन्तु मिञ्ज मिञ्जतात् मिञ्जतं मिञ्जता मिञ्जानि मिञ्जाव मिञ्जाम लङि अमिञ्जत् अमिञ्जताम् अमिञ्जन् अमिञ्जः अमिञ्जतम् अमिञ्जत अमिञ्जम् अमिञ्जाव अमिञ्जाम विधिलिङि मिञ्जेत् मिञ्जेतां मिञ्जेयुः मिञ्जेः मिञ्जेतं मिञ्जेत मिञ्जेयं मिञ्जेव मिञ्जेम आशीर्लिङि मिञ्जात् मिञ्जास्तां मिञ्जासुः मिञ्जाः मिञ्जास्तं मिञ्जास्त मिञ्जासं मिञ्जास्व मिञ्जास्म ततः लुङि अमिञ्जीत् अमिञ्जिष्टाम् अमिञ्जिषुः अमिञ्जीः अमिञ्जिष्टम् अमिञ्जिष्ट अमिञ्जिषम् अमिञ्जिष्व अमिञ्जिष्म लृङि अमिञ्जिष्यत् अमिञ्जिष्यताम् अमिञ्जिष्यन् अमिञ्जिष्यः अमिञ्जिष्यतम् अमिञ्जिष्यत अमिञ्जिष्यम् अमिञ्जिष्याव अमिञ्जिष्याम इति इमानि रूपाणि मिजि भाषार्थकस्य धातोः भवन्ति अग्रे धातुः पिजि इति अस्ति ततः लुजि भजि लघि त्रसि पिसि कुसि दशि कुशि एते सर्वेपि इदितः वर्तन्ते मध्ये घट इति इदित् नास्ति घटि इति इदित् अस्ति अग्रे ततः ब्रूहि तदनन्तरं बर्ह वल्ह गुप धूप विच्छ चीव पुथ लोकृ लोचृ णद
कू णद कुप तर्क वृथु वृथु आम् बहवः धातवः इदितः वर्तन्ते अपि। अस्तु, इतः अग्रे धातून् वयम् अग्रिमपाठे एव पठिष्यामः। अद्य मिजि इति धातुं यावत् रूपाणि एव अस्माभिः अत्र उक्तानि। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तु क्रियपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे 28 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।